हरि ओम्, नमस्सर्वेभ्यः। अद्य सेप्टेम्बर् मासस्य एकविंशतितमदिनाङ्के गीतासोपानद्वितीयभागस्य तृतीयकक्षां प्रति सर्वेभ्यः स्वागतम्। एकवारं गतकक्षायाः पुनरावर्तनम्। अत्र गतकक्षायाम् उपपदविभक्तिः वयं दृष्टवन्तः, यथा वर्जनार्थे विना इति, यत्र वर्जनम् इति अर्थः भवति, तत्र विना इति यदि वयं प्रयुज्महे तदानीं तत्र द्वितीया, तृतीया, पञ्चमी विभक्त्याः भवन्ति इति वयं ज्ञातवन्तः। उदाहरणार्थं जलेन विना मीनाः न, क्षम्यतां, जलं विना मीनाः न जीवन्ति, द्वितीयः प्रयोगः। तथैव जलेन विना मीनाः न जीवन्ति, तृतीयः प्रयोगः। तथैव जलात् विना मीनाः न जीवन्ति इत्येवं तत्र विभक्तित्रयमपि भवितुम् अर्हति। तत्र अर्थः तु समानः एव भवति, वर्जनम् इति। तथैव अस्मिन्नेव अर्थे पुनः ऋते इति पुनः इतोपि एकम् उपपदम् अस्ति। तस्य अर्थः अपि तत्र विना इत्यस्मिन्नेव अर्थे एव ऋते इत्यस्य प्रयोगः भवति। इत्युक्ते ऋते इत्यस्य अर्थः वर्जनम् इति अर्थः भवति। तत्र यत्र यस्मिन् अर्थे विना इत्यस्य प्रयोगः भवति तत्र ऋते इत्यस्य प्रयोगं कर्तुं शक्नुमः, परन्तु अत्र पञ्चमीविभक्तिः प्रयोक्तव्या। उदाहरणार्थं जलात् ऋते मीनाः न जीवन्ति इति उदाहरणं। तथैव तुल्यार्थे सदृश इति, सदृश इति उपपदम् अस्ति, यत्र तुल्यम् अथवा समानम् इति अर्थः भवति। तत्र सदृश इति तस्मिन् प्रयोगे तदानीं षष्टिविभक्तिः अथवा तृतीयविभक्तिः भवितुम् अर्हति। उदाहरणार्थं रामेण सदृशः कः अस्ति, अन्यः कः अस्ति इति उदाहरणं दृष्टवन्तः। तथैव रामस्य सदृशः अन्यः कः अस्ति इत्येवं विभक्तिद्वयमपि तत्र भवितुम् अर्हति। अनन्तरं लक्षणार्थे प्रति इति पुनः उपपदम् अस्ति। तस्य अर्थः यदि लक्षणम् इति भवति तदानीं अत्र द्वितीयविभक्तिः भवति। उदाहरणार्थं गृहं प्रति गच्छामि, गुरुं प्रति पृच्छामि। सो एवं लक्षणार्थे यदि प्रति इत्यस्य प्रयोगः भवति तर्हि तत्र द्वितीयविभक्तिः भवति। अनन्तरं धिक् इति यत्र निन्दा इति अर्थः भवति तत्र द्वितीयविभक्तिः भवति। धिक् त्वां, धिक् कौरवान् इत्येवं वयम् उदाहरणानि दृष्टवन्तः। अद्य किञ्चित् नामपदम् इत्युक्ते नामपदस्य विषये किञ्चित् वयं जानीमः। वयं पूर्वमेव जानीमः नामपदम् इत्युक्ते तत्र अंशत्रयं भवति, विभक्ति, वचनं, लिङ्गम् इत्येवं अंशत्रयं भवति। एवं तत्र विभक्तिरूपाणि अपि भवन्ति, अनन्तरं त्रिषु लिङ्गेषु रूपाणि भवन्ति, अनन्तरं तत्र पुनः लिङ्गभेदः भवति इत्येवं वयं दृष्टवन्तः नामपदम् इत्युक्ते। उदाहरणार्थं राम इति शब्दः अस्ति, राम इति प्रातिपदिकं, तस्य प्रातिपदिकस्य प्रथमाविभक्तिः एकवचनरूपं रामः इति भवति। अत्र रामः इति नामपदम् अस्ति। इदानीम् एकवारं रामः इत्यस्य पदस्य विभजनं वर्णशः कुर्मश्चेत् रेफः, आकारः, मकारः, अकारः इत्येवं वर्णक्रमः अस्ति। तत्र अन्ते अकारः अस्ति, अतः अयं शब्दः अकारान्तः शब्दः इति उच्यते, रामशब्दः अकारान्तः इति। तथैव हरि इति शब्दं स्वीकुर्मश्चेत् तत्र हरि इति प्रातिपदिकं, हरिः इति प्रथमाविभक्ति एकवचनरूपं, तत्र पुनः वर्णक्रमः एवं भवति। अत्र हकारः, अकारः, रेफः, इकारः। अत्र इकारः इति अन्ते वर्तते, अतः एषः शब्दः इकारान्तः शब्दः भवति। तथैव गुरु इति शब्दः, तत्र पुनः
अन्तिमवर्णः उकारः अस्ति, अतः उकारान्तः शब्दः भवति। एवमेव पितृ इति शब्दं स्वीकुर्मश्चेत् तत्र पुनः प्रथमाव्यक्तिः एकवचनरूपं पिता इति भवति, अन्ते ऋकारः अस्ति अतः ऋकारान्तः शब्दः इति उच्यते। तथैव सीता इति स्त्रीलिङ्गशब्दः अस्ति, तत्र पुनः तत्र प्रथमाव्यक्तिः एकवचनरूपमपि सीता एव भवति, तत्र अन्ते आकारः वर्तते अत्र, अतः अयं शब्दः आकारान्तः इति उच्यते। एवं नदी इति शब्दं स्वीकुर्मश्चेत् तत्र ईकारः वर्तते अन्ते, अतः ईकारान्तः इति उच्यते। तथैव फलशब्दः, यत्र नपुंसकलिङ्गे फल इति अकारान्तशब्दः। सो एवम् अत्र पश्यामश्चेत् अत्र रामशब्दतः फलशब्दपर्यन्तम् अत्र अन्ते यः वर्णः वर्तते तदन्तं भवति सः शब्दः। उदाहरणार्थं यदि अकारान्तः अकारेण यदि सः शब्दः अन्त्यते तर्हि सः शब्दः अकारान्तः इति उच्यते। सो एवम् अत्र पश्यामश्चेत् अन्तिमवर्णः स्वरः अस्ति अत्र। एतावत्पर्यन्तम् एतेषां शब्दानां विभक्तिरूपाणि अनन्तरं लिङ्गवचनविभक्तिरूपाणि वयं दृष्टवन्तः, परन्तु एतान् विहाय अन्य केचन शब्दाः अथवा अन्यशब्दाः अपि सन्ति, तेषाम् अन्ते स्वराः न भवन्ति। स्वराः इत्युक्ते आ इ उरु एवं यत्र ववल्स् इति आङ्ग्लभाषया वक्तुं शक्नुमः। सो अत्र अन्य केषाञ्चन शब्दानाम् अन्ते स्वराः न भवन्ति, तत्र व्यञ्जनं भवति। उदाहरणार्थं भवत् इति शब्दं वयं जानीमः, तत्र प्रथमाविभक्ति एकवचनरूपं भवान् इति भवति, परन्तु प्रातिपदिकं भवत् इति प्रातिपदिकम्। अत्र अन्तिमवर्णः भकारः, अकारः, वकारः, अकारः, तकारः, अत्र अन्तिमवर्णः तकारः अस्ति, अतः अयं शब्दः तकारान्तः इति उच्यते। सो अत्र पश्यामश्चेत् पूर्वम् आ इ उ रु अत्र तत्र स्वरः अस्ति अन्ते, अत्र तकारः इति व्यञ्जनम् इति अस्ति। तथैव अन्य कानिचन उदाहरणानि सन्ति, सुहृत् इति स्वीकुर्मश्चेत् तत्र पुनः प्रथमाव्यक्ति एकवचनरूपं सुहृत् इति भवति, तत्र पुनः अन्ते दकारः वर्तते, अतः अयं शब्दः दकारान्तः इति उच्यते। पुनः विद्वस्, अत्र सकारः अन्ते वर्तते अतः सकारान्तः, अत्र विद्वस् शब्दस्य प्रथमाव्यक्ति एकवचनरूपं विद्वान् इति भवति। तथैव धनुष् इति शब्दः, अत्र प्रथमाविभक्ति एकवचनरूपे धनुः इति रूपं भवति। अनन्तरम् अन्तिमवर्णः प्रातिपदिकस्य अन्तिमवर्णः षकारः अस्ति, अत्र सर्वदा यदि वयम् एवं तकारान्तः, दकारान्तः, सकारान्तः, षकारान्तः इति वदामः तदानीं प्रातिपदिकस्य अन्ते सः वर्णः अस्ति इति अर्थः। स प्रातिपदिकस्य अन्ते यः वर्णः अस्ति तदन्तः भवति सः शब्दः। तथैव अत्र राजन् इति शब्दं स्वीकुर्मश्चेत् तत्र राजन् इति प्रातिपदिकं, राजा इति प्रथमाविभक्ति एकवचनरूपं, तत्र पुनः प्रातिपदिकवर्णक्रमं पश्यामश्चेत् अन्ते नकारः अस्ति अतः अयं शब्दः नकारान्तः इति भवति। अनन्तरं वाच् इति प्रातिपदिकं, तत्र प्रथमाविभक्ति एकवचनरूपं वाक् इति भवति, तत्र पुनः अन्ते चकारः वर्तते, प्रातिपदिकस्य अन्ते चकारः वर्तते अतः अयं शब्दः चकारान्तः इति उच्यते। एवमेव बिषज् इति शब्दः, तत्र प्रथमाविभक्ति एकवचनरूपं बिषक् इति भवति, तत्र अन्ते जकारः वर्तते अतः अयं शब्दः जकारान्तः इति उच्यते। अत्र पश्यामश्चेत् अत्र ये शब्दाः वामपार्श्वे सन्ति तत्र सर्वत्र तेषां सर्वेषाम् अन्ते अपि स्वराः सन्ति, तथैव दक्षिणपार्श्वे स्थितानां शब्दानां सर्वेषामपि अन्ते हल् वर्णः, व्यञ्जनवर्णः अस्ति, त द इस् इष् इन् इच् ज् एवं हल् वर्णाः सन्ति। अत्र स्वराणां नाम अस्ति व्याकरणे अच् इति, तथैव व्यञ्जनानां नाम अस्ति हल् इति, अतः ये शब्दाः येषाम् अन्ते स्वराः सन्ति ते सर्वे अज् प्लस् अन्ताः, अजन्ताः इति उच्यन्ते।
येषाम् अन्ते व्यञ्जनानि इत्युक्ते हल् वर्णाः सन्ति ते सर्वे अपि हल् अन्ताः हलन्ताः इति उच्यन्ते. अतः नामपदम् इति स्वीकुर्मः चेत् तत्र भागद्वयं भवति अजन्ताः हलन्ताः इति. अत्र पुनः यदि यथा अजन्तशब्दः रामशब्दः अस्ति तत्र पुनः लिङ्गवचनविभक्त्यनुसारं रूपाणि भवन्ति तथैव अत्र हलन्तशब्दानामपि एकविंशति विभक्तिरूपाणि भवन्ति तत्रापि. स प्रायः अस्मिन् गीतासोपन द्वितीयभागे हलन्तशब्दानां विषये वयम् अध्ययनं कुर्मः. एतावत्पर्यन्तं गीतासोपनप्रथमभागे अजन्तशब्दानाम् अध्ययनं वयं कृतवन्तः. इदानीं गीतासोपनद्वितीयभागे हलन्तशब्दानाम् अभ्यासं वयं कुर्मः. अत्र हलन्ताः, अत्र पुनः यथा तत्र अजन्ताः इति स्वीकुर्मश्चेत् तत्र अनेकशब्दाः सन्ति परन्तु तेषां सर्वेषाम् अध्ययनं वयं न कृतवन्तः. सामान्यतया मुख्यतया अकारः, इकारः, उकारः, येषाम् अन्ते ये शब्दाः सन्ति तेषाम्, अनन्तरं तथैव ऋकारान्तः, एवं एतेषाम् अध्ययनमेव वयं गीतासोपनं प्रथमभागे कृतवन्तः. पुनः तत्र ओकारान्तशब्दाः अपि अस्ति, एवं विभिन्नशब्दाः सन्ति औकारान्तः, ओकारान्तः, एवं तत्र तेषां विषये अध्ययनं न कृतवन्तः. अत्र तथैव अत्र पुनः हलन्तशब्दानां विषये गीतासोपनद्वितीयभागे सर्वेषां हलन्तशब्दानाम् अध्ययनं न भवति, केवलं तत्र अत्र चितानां शब्दानामेव अध्ययनं वयं कुर्मः. उदाहरणार्थं पुल्लिङ्गशब्दः, पुल्लिङ्गे पुल्लिङ्गं स्त्रीलिङ्गं नपुंसकलिङ्गम् इति उपरि अस्ति. अत्र जकारान्तः शब्दः बिषज् इति पुल्लिङ्गशब्दः, तथैव तकारान्तः मरुत् शब्दः, तथैव स्त्रीलिङ्गे सरित् शब्दः, नपुंसकलिङ्गे जगत् शब्दः. अनन्तरं दकारान्ते पुल्लिङ्गे सुहृत् इति शब्दः, स्त्रीलिङ्गे विपद् इति शब्दः. अनन्तरं सकारान्ते विद्वस् शब्दः, अनन्तरं नपुंसकलिङ्गे वचस् शब्दः. अनन्तरं षकारान्ते स्त्रीलिङ्गे आशिष् इति शब्दः, तथैव धनुष् इति शब्दः. अनन्तरं षकारान्ते दिश् इति शब्दः, अनन्तरं चकारान्ते वाच् इति शब्दः, अनन्तरं नकारान्ते योगिन् इति शब्दः. अत्र इत्युक्ते अन्य रिक्तस्थानेषु शब्दाः न सन्ति वा इत्युक्ते शब्दाः सन्ति परन्तु अस्माकं पाठ्यक्रमे ते शब्दाः न उक्ताः सन्ति. अनन्तरम् उदाहरणं जकारान्तशब्दः पुल्लिङ्गे बिषज् इति वदामश्चेत् एकः एव शब्दः अस्ति वा इति पृच्छामश्चेत् तथा तत्र पुनः नास्ति. तथा पुनः बिषज् इति उदाहरणम्, एवं जकारान्तशब्दानां बिषज् शब्दानां यानि रूपाणि भवन्ति तानि सर्वाणि रूपाणि पुनः अन्यजकारान्तशब्दानामपि भवन्ति. तथैव यथा मरुत् शब्दस्य रूपाणि भवन्ति तथैव अन्य तकारान्तशब्दानां रूपाणि अपि भवन्ति. सो एवं प्रत्येकस्मात् अपि एकं शब्दं स्वीकृत्य तत्र तस्य शब्दस्य वयं विभक्तिरूपाणि वयं जानीमः. परन्तु अत्र अन्यः विषयः, यदि अत्र विभक्तिरूपाणि वयं वदामः तत्र विभक्तिप्रयोगविषये कोऽपि भेदः नास्ति. उदाहरणार्थं स्वर हजन्तानां प्रथमाविभक्तिप्रयोगः यत्र भवति तत्र हलन्तानां प्रथमाविभक्तिप्रयोगं कर्तुं शक्नुमः. अत्र विभक्तिप्रयोगे नियमः भिन्नः नास्ति. अत्र समानः नियमः अत्र अपि, अत्र ये हल अजन्तानां कृते ये नियमाः सन्ति ते एव नियमाः अत्र विभक्तीनां, ते एव नियमाः अत्र हलन्तानां कृते अपि भवन्ति. परन्तु केवलम् अत्र विभक्तिरूपाणि भिन्नानि भवन्ति हलन्तानां कृते. अनन्तरम् एकम् उदाहरणं स्वीकुर्मः. प्रथमाविभक्तिं वयं पठामः अत्र हलन्तशब्दानाम्. उदाहरणमस्ति अत्र अध्ययने पुल्लिङ्गस्त्रीलिङ्गयोः प्रथमाविभक्ति अलन्तशब्दानां रूपाणि. अत्र एकवचनं, द्विवचनं, बहुवचनं. अत्र सामान्यतया कथं भवति,
अलन्ताः इत्युक्ते अन्ते हल् वर्णः भवति. तदनन्तरं कस्यचित् स्वरस्य योजनेन तत्र प्रथमाविभक्तिरूपं भवति सामान्यतया अत्र पुल्लिङ्गे स्त्रीलिङ्गे. उदाहरणार्थं सुहृद् इति शब्दः अस्ति पुल्लिङ्गशब्दः. सो अत्र एकवचने तत्र परिवर्तनं किमपि नास्ति. अत्र प्रातिपदिकं यथा भवति तथैव एकवचनरूपम् अपि भवति. सुहृद् इत्युक्ते एकवचने सुहृद् एव, इत्युक्ते सुहृद् इत्युक्ते मित्रम् इति अर्थः. तद् मित्रम् इति वयं वदामश्चेत् तत्र सः सुहृद् इति वक्तुं शक्नुमः. परन्तु अत्र सुहृद् इति सुहृद् इति रूपं दृष्ट्वा सः शब्दः पुल्लिङ्गः वा स्त्रीलिङ्गः वा नपुंसकलिङ्गः वा इति वक्तुं न शक्नुमः. अतः वयं शब्दकोशं दृष्ट्वा एव अवगन्तुं शक्नुमः. यथा अन्य स्वराणां विषये यदि अजन्ताः शब्दाः भवन्ति, यदि ह्रस्व अकारः भवति तत्र पुल्लिङ्गं वा नपुंसकलिङ्गं वा भवितुम् अर्हति. यदि दीर्घं भवति अन्ते तर्हि स्त्रीलिङ्गं भवति इत्येवं वयं ऊहितुं शक्नुमः. परन्तु अत्र हलन्तशब्दानां कृते तादृश ऊहनं न शक्यते. अत्र सर्वत्रापि सर्वदा सुहृद् इति यदि वयं सर्वदा यदि शब्दकोशं वयं पश्यामः तत्र लिङ्गयानं सम्यक् भवति. उदाहरणं सुहृद् इति शब्दं स्वीकुर्मः, तत्र एकवचने किमपि परिवर्तनं न भवति. सुहृद् सुहृद् एव भवति, सः सुहृद् इति सम्यक् वाक्यं. तथैव द्विवचने औकारः अन्ते युज्यते. उदाहरणार्थं सुहृद् इति अस्ति, औकारयोजनेन सुहृदौ इति रूपं. तथैव बहुवचने अह इति युज्यते, तत्र सुहृद् अह सुहृदः इति रूपम्. एवं प्रथमाविभक्तिरूपाणि भवन्ति सुहृद् सुहृदौ सुहृदः. अत्र पुल्लिङ्गे स्त्रीलिङ्गे एवमेव रूपाणि भवन्ति. एकवचने परिवर्तनं नास्ति, द्विवचने औ, बहुवचने अह इति युज्यते. स अन्यदेकम् उदाहरणं पश्यामः. मरुत् इति शब्दः, मरुत् इति पुनः पुल्लिङ्गशब्दः. अस्य अर्थः अस्ति वायुः इति अर्थः. अत्र एकवचने तत्र परिवर्तनं नास्ति, मरुत् इत्येव भवति. द्विवचने मरुतौ, मरुतः इति बहुवचनं. सो मरुत् मरुतौ मरुतः इति. उदाहरणार्थं वायुः वहति इति वदामश्चेत् तत्र पुनः मरुत् वहति इति प्रयोगं कर्तुं शक्नुमः. अनन्तरं सरित् इति शब्दः, अयं शब्दः स्त्रीलिङ्गशब्दः. पुनः अत्र पश्यामः मरुत् अस्ति पुल्लिङ्गशब्दः, सरित् इति अस्ति तत्र स्त्रीलिङ्गशब्दः. अत्र एवं प्रातिपदिकं दृष्ट्वा अथवा एकवचनरूपं दृष्ट्वा वा वयं लिङ्गं निर्मातुं न शक्नुमः. अत्र शब्दकोशस्य आवश्यकता अस्ति. अत्र सरित् इति शब्दं स्वीकुर्मश्चेत् तत्र स्त्रीलिङ्गं, तस्य अर्थः अस्ति नदी इति अर्थः. अत्र एकवचने परिवर्तनं न भवति, सरित् इत्येव प्रयोगः. तथैव द्विवचने सरितौ, बहुवचने सरितः इति. अनन्तरं विपद् इति शब्दः, विपद् इति स्त्रीलिङ्गशब्दः. तत्र एकवचने विपद् इति प्रयोगः, द्विवचने विपदौ, बहुवचने विपदः इति. अनन्तरं वेदवित्, वेदविद् इति पुल्लिङ्गशब्दः. तत्र एकवचने वेदविद्, द्विवचनं द्विवचने वेदविदौ, बहुवचने वेदविदः इत्येवं सर्वत्र एकवचने परिवर्तनं न भवति. द्विवचने औकारः, बहुवचने अह इति उच्यते. स अयं नियमः सामान्यतया सर्वेषाम् अलन्तानां कृते पुल्लिङ्गे स्त्रीलिङ्गे अयं नियमः युज्यते प्रथमाविभक्ति प्रथमाविभक्त्यौ. अत्र एतावत्पर्यन्तं प्रश्नाः सन्ति वा? एनी क्वशन्स् स्टिल् हियर्? अस्तु, यदि वयम् अत्र सम्यक् अवगतवन्तः तर्हि वयम् अग्रे गच्छामः. तत्पूर्वं लघु अभ्यासः अपि अस्ति. अत्र अधः आवलिः अस्ति, तत्र हलन्तशब्दानां
प्रातिपदिकानि तथैव तेषाम् अर्थाः अपि सन्ति। तान् दृष्ट्वा तेषां प्रयोगं वयं वाक्ये कुर्मः। सुहृद् इत्युक्ते मम सुहृद् सुहृद् मित्रमस्ति एवं वयं वक्तुं शक्नुमः। अत्र अभ्यासे प्रथमं सामान्यवाक्यं मित्रम् इति उपयुज्य एकं वाक्यं वदामः, अनन्तरं तस्मिन्नेव वाक्ये सुहृद् इति शब्दस्य अपि प्रयोगं वयं कुर्मः। अत्र यथा वयं दृष्टवन्तः, अत्र सामान्यतया औकाराः अकाराः द्विवचनबहुवचनयोः तथैव एकवचने प्रातिपदिकरूपमेव प्रयुज्यते प्रथमाभक्तौ। तथैव अन्ये केचन शब्दाः सन्ति, तेषाम् अन्ते पुनः हलन्ताः एव भवन्ति, परन्तु रूपाणि भिन्नानि भवन्ति। सो द फार्म्स् विल् बि डिफ़्रेण्ट्। सो उदाहरणं पश्यामः, वाच् इति शब्दः, तत्र द्विवचनबहुवचनयोः रूपे यथापूर्वं समये भवतः, अत्र वाचौ वाचः, परन्तु एकवचने चकारात् अपेक्षया ककारः भवति, तत्र वाक् इति भवति एकवचने, अतः रूपाणि वाक् वाचौ वाचः इति। अत्र वाच् इति स्त्रीलिङ्गपदमस्ति, तस्य स्त्रीलिङ्गप्रातिपदिकमस्ति, तस्य अर्थः वाणी अथवा भाषा इति अर्थः भवति। अत्र रूपाणि वाक् वाचौ वाचः। सामान्यतया येषां हलन्तानाम् अन्ते च वर्गः भवति, च वर्गः भवति, तेषां सर्वेषाम् एकवचन अन्ते, एकवचनरूपस्य अन्ते ककारः श्रूयते। च वर्गः इत्युक्ते च च जज्ज। सो येषां हलन्तानाम् अन्ते च च वर्गः भवति, श इत्युक्ते च वर्गवर्णः भवति, तेषाम् एकवचनरूपे ककारः अन्ते श्रूयते, वाक् इति उदाहरणम्। अनन्तरं बिषज् इति, बिषज् इत्युक्ते वैद्यः इति पुल्लिङ्गशब्दः, तत्र पुनः जकारः अस्ति, जकारान्तशब्दः, जकारः पुनः चवर्गः अस्ति इत्युक्ते च छ जज्ज। अत्र जकारः इति चवर्गवर्णः, अतः तत्रापि तस्य पुनः ककारः भवति, बिषक् इति रूपम्। अनन्तरं द्विवचने बिषजौ बिषजः इति, तत्र बिषजौ बिषजः तत्र भेदः नास्ति, केवलम् एकवचने एव चवर्गस्य ककारत्वं भवति। अनन्तरं दिश् इति शब्दः, अत्र षकारः अपि, यत्र षकारः भवति तत्र पुनः ककारः भवति एकवचने। अत्र दिश् इति स्त्रीलिङ्ग प्रातिपदिकमस्ति, इत्युक्ते डैरेक्षन् इति मीनिङ्ग् आङ्ग्लभाषया। अत्र दिश् तस्य एकवचनरूपं दिक् इति भवति, अनन्तरं द्विवचने दिशौ इति, अनन्तरं बहुवचने दिशः इति। अत्र एवं यत्र चवर्गः भवति तत्र ककारः, तथैव अयमेव नियमः यत्र शकारः भवति तत्र अपि ककारः वर्तते अन्ते, परन्तु द्विवचनबहुवचनयोः भेदः नास्ति। अत्र उदाहरणवाक्यानि सन्ति, उदाहरणप्रातिपदिकानि सन्ति, वाच् इति स्त्रीलिङ्गे अस्य अर्थः वाणी इति, एकवचने वाक् इति भवति, अनन्तरं बिषज् इति वैद्यः इति अर्थः पुल्लिङ्गशब्दः, एकवचने बिषक् इति भवति, दिश् इति स्त्रीलिङ्गशब्दः, एकवचने दिक् इति भवति, अनन्तरं त्वच् इत्युक्ते चर्म इति अर्थः, तस्य तद् स्त्रीलिङ्गशब्दः अस्ति, तस्य एकवचनरूपं त्वक् इति भवति, अनन्तरं वनिज् इति पुल्लिङ्गशब्दः, तस्य अर्थः आपणिकः इति, तत्र वनिज् इत्यस्य जकारः चवर्गे अस्ति, अतः वणिक् इति प्रथमाविभक्ति एकवचनरूपं भवति, वणिक् वणिजौ वणिजः इति। अनन्तरं ऋत्विज् इति पुरोहितः इति अर्थः, तत्र पुनः जकारः श्रूयते, पुल्लिङ्गशब्दः, अतः ऋत्विक् ककारः भवति अन्ते एकवचनस्य अन्ते। सो यदि वयं अभ्यासं कर्तुं शक्यते चेत् वयं कर्तुं शक्नुमः। So we'll try to make sentences with regular word like Vani, Vaithya or Stree or something. Sakshamitam and Apanika.
And similarly, we'll try to make equivalent halanta shabda vakyams also. Atra evameva yatra chakara chavargaha chavargavarnaha bhavati tatra kakaraha bhavati ekavachane tateva shaka shavargaha yatra bhavati adhitite shakarantaha yatra bhavati tatra kakaraha bhavati ekavachanasya ante. Antram evameva anya kechana shabda api santi तेषामपि रूपाणि भिन्नानि भवन्ति. मरुत् इति वयं जानीमः, मरुत् मरुतौ मरुतः. एवमेव अन्यशब्दाः, योगिन् इति शब्दः, अत्र नकारान्तशब्दः अस्ति. यदि तकारान्तशब्दः, सामान्यतया एतादृशशब्दाः पुल्लिङ्गे एव भवन्ति. अत्र योगिन् इति नकारान्तशब्दः इति भवति सामान्यतया एकवचने. सामान्यतः द्विवचनबहुवचनयोः भेदः नास्ति. योगी योगिन् प्लस् औ योगिनौ, योगिन् प्लस् आ योगिनः. परन्तु एकवचने नकारः गच्छति, अनन्तरं तत्पूर्वं यः स्वरः अस्ति तस्य दीर्घः भवति. योगिन् इति शब्दः, तत्र नकारः गच्छति, तत्पूर्वम् इकारः अस्ति, इकारस्य दीर्घत्वं भवति, अतः योगी इति भवति रूपम्. योगिन् योगी इति एकवचनरूपं, द्विवचने योगिनौ, बहुवचने योगिनः इति. अन्यदपि एकम् उदाहरणं पश्यामः. अधिकारिन् इति रूपं, तत्र पुनः नकारः गच्छति, अनन्तरं रि इत्यत्र इकारः वर्तते, तस्य दीर्घस्वरः भवति, अत्र अधिकारी इति रूपम्. अधिकारी, अधिकारिणौ, अधिकारिणः. अनन्तरं पुनः अत्र अस्माभिः अवधातव्यम् अत्र नकारस्य णत्वं अभवत्. अनन्तरं सुखिन् इति अन्यः शब्दः, तत्र पुनः नकारः गच्छति. खि इत्यत्र इकारस्य दीर्घत्वं भवति, अत्र सुखी इति भवति. सुखी, सुखिनौ, सुखिनः. अनन्तरं संन्यासिन् इति, अत्र पुनः संन्यासी इति ईकारः, अनन्तरं संन्यासिनौ, अनन्तरं संन्यासिनः. अत्र एवं यत्र नकारः भवति तत्पूर्वं यः स्वरः अस्ति तस्य स्वरस्य दीर्घत्वं भवति, तथैव नकारस्य अपि लोपः भवति. अतः योगिन् शब्दस्य योगी, अधिकारिन् शब्दस्य अधिकारी, अनन्तरं सुखिन् शब्दस्य सुखी, अनन्तरं संन्यासिन् शब्दस्य संन्यासी इति शब्दः. तथैव अन्य केचन शब्दाः अपि सन्ति, योगिन्, अधिकारिन्, सुखिन्, संन्यासिन्, ज्ञानिन्, गुणिन्, विद्यार्थिन्, अनन्तरं निवासिन्, सुखिन्, अनन्तरं कुशलिन्, एवं रूपाणि. अत्र प्रथमाविभक्ति एकवचनरूपाणि योगी, अधिकारी, सुखी, संन्यासी, ज्ञानी, गुणी, विद्यार्थी, निवासी, सुखी, कुशली इति रूपाणि. अत्र यदि शक्यते वयं लघु अभ्यासं कृत्वा अग्रे गच्छामः. अद्यतनकक्षायाः संक्षेपः, नामपदं द्विविधं भवति इति दृष्टवन्तः. अजन्तनामपदं, हलन्तनामपदम् इति. अनन्तरम् अलन्तानां रूपाणि भिन्नानि भवन्ति. तत्र प्रथमाविभक्ति विभक्त्याः पठनम् आरब्धवन्तः वयम्. अत्र प्रथमाविभक्ते विभक्तौ पुल्लिङ्गे स्त्रीलिङ्गयोः रूपाणि वयं पठन्तः स्मः. अनन्तरं अग्रे वयम् अन्य केचन रूपाणि, अन्य केचन शब्दाः अपि सन्ति, तेषामपि वयम् अध्ययनं वयम् अग्रिमकक्षायां वयं कुर्मः. दट्स् आल् फर् टुडे. थेङ्क्स् फर् वाचिङ्ग् दिस् आन्लैन्. Please subscribe to this channel, usanskrit.today, to watch more videos like this. Share this video with your friends, interested people or group. And please use the comment section to post any exercise answers in the comment section. And also use the comment section for posting any feedbacks or any suggestions about this series. Thanks for watching this online. Let us meet in the next session. Dhanyavadaha.